शिक्षक दिनम इति विषये संस्कृते निबन्धः। शिक्षकः गुरुः च पर्यायवाचक शब्दौ। प्राचीनकाले गुरुः आसीत्, अधुना च शिक्षकः। परं शब्दस्य अर्थे या कल्पना वर्तते सा सर्वकालेषु एका एव। यः अस्माकं मार्गदर्शनं करोति सः अस्माकं गुरुः। इदं मार्गदर्शनं केवलं अभ्यासविषये नास्ति, परं जीवनमूल्यानां विषये कार्यविषयेपि भवितुं शक्नोति। गुरोः स्थानम् अतीव उच्चम् अस्ति। कस्यापि कार्यस्य शुभारम्भाय गुरोः आशीर्वादः आवश्यकः। परं गुरुः केवलम् अस्माकम् अध्यापकः नास्ति, सः अस्माकं मार्गदर्शकः, पिता, माता, मित्रं, देवः च अस्ति। अतः एव अस्माकं विद्यालये शिक्षकदिनस्य भव्यः कार्यक्रमः अभवत्। अस्मिन् कार्यक्रमे अस्माकं सभागृहं सुसज्जितम् आसीत्। प्रथमं त्रयः छात्राः मञ्चे स्थित्वा कार्यक्रमं समचालयन्। ते शिक्षानां शिक्षकदिनस्य महत्त्वं च सर्वान् अकथयन्। तस्मात् अनन्तरं ते सर्वेषां शिक्षकानाम् अभिनन्दनम् अकुर्वन्। कार्यक्रमे विविधाः बालकाः आगत्य शिक्षकविषयकः स्वरचनाः अश्रावयन्। केचन छात्राः सुन्दराः कविताः अरचयन्। अन्यः एकः गणः स्वरचितं शिक्षकविषयकं गीतम् अगायत्। वयं शिक्षकैः सह मनोरञ्जनक्रीडाः अपि अक्रीडाम। अन्ते शिक्षकानाम् आशीर्वादान् प्राप्य वयं कार्यक्रमस्य अन्तम् अकुर्वन्। शिक्षकाः अस्माकं जीवने अतीव महत्त्वपूर्णाः सन्ति। ते अस्माकं विद्यालये अभ्यासम् अनुशासनं पाठयन्ति, तस्मात् अधिकं च जीवनमूल्यानि पाठयन्ति। अतः एव योग्यम् उक्तं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः।